विलोहितः गोपा अदृशन्नदृशन्नुदकार्यः उदैनं विश्वाभूतानि सदृष्टो मृडयातिनः अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः धनुवनस्त्वं पयोरात्मयोर्जायाश्च देहस्त इषवः पराता भगवोपा मदत्यधरस्वणो सहस्राक्षशते शुधे शिवो नः सुमना भवा यन्दनुक्कमर्दिनो विशल्यो भानवामुतानेशन्नस्येषव आभुरस्य निषङ्गतिः केतर्वेणुस्तमगस्ते बभूवते तनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा अस्ते अस्त्वायुधानानाददाय धृष्टवे उवाभ्यामुदते नमो बाहुभ्यां तव धन्वने हेतिरस्वान् वृणत्व विश्वतः य इषुदिष्टवारे अस्मन्निदेहितो नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय काल रुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशां च पदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पदये नमो नमः सस्मिञ्जराय विषेमदे पथीनां पदये नमो नमो बभ्लुषाय विव्याधिनेत्रां पदये नमो नमो हरिकेशायोपवीतिने पुष्टानां पदये नमो नमो भवस्य हेत्य जगदां पदये नमो नमो रुद्राय तदाविने क्षेत्राणां पदये नमो नमः सूताय हत्याय वनानां पदये नमो नमो लोहिताय स्तपदये वृक्षाणां पदये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पदये नमो नमो भुवन्तये वारिवस्कृताय औषधेन पदये नमो नमः उच्चैर्घोषाय क्रन्धयते पत्तेन पदये नमो नमः कृत्स्नवेदाय धावते सत्वनः पदये नमः सहमानाय निर्व्याधिन आव्याधिन पदये नमो नमः ककुबाय निजङ्गिने सेनानां पदये नमो नमो निजङ्गिने परिवञ्चते स्थायूनां पदये नमो नमो निचेरवे परिचरायारण्यान पदये नमो नमः सृगाविभ्यो जिगागुं सद्भ्यो मुष्णद पदये नमो नमो शिवद्भ्यो रक्षं चरद्भ्यः प्रगुन्दानां पदये नमो नमः उर्शेषिणे गिरिचराय गुलुञ्जानां पदये नमो नमः इषुमद्भ्यो जनुगादिभ्यश्च वो नमो नमः आदरुभारेभ्यः प्रतिददानेभ्यश्च वो नमो नमः आयच्च